सुभाषितानि। अस्तु, एकवारं पठित्वा अनन्तरम् अभ्यासान् प्रति गच्छामः, अभ्यासान् पश्यामः। पलोमि पठति वा प्रथमं सुभाषितम्? सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। अन्वयः सर्वे सुखिनः भवन्तु, सर्वे निरामयाः सन्तु, सर्वे भद्राणि पश्यन्तु, कश्चित् दुःखभाग् भवेत्। तात्पर्यात् जगति सर्वे जनाः सुखयुक्ताः भवन्तु, सर्वे रोगरहिताः भवन्तु, सर्वे मङ्गलं पश्यन्तु, कश्चित् अपि दुःखयुक्तः न भवति। सम्यक्। द्वितीयं सुभाषितं पावकी वदति वा? विद्या दृश्यते वा? विद्या ददाति विनयं विनयाध्याति पात्रतां। विनयाध्याति पात्रतां, पात्रत्वार्धनं माप्नोति, धर्म ततः सुखम्। अन्वयं वदतु। विद्या विनयं ददाति विनयात् पात्रतां यति पात्रत्वाद् धनम् आप्नोति, धनाद् धर्म ततः सुखम्। तात्पर्यात् विद्या अस्मभ्यं विनयं ददाति, विनयेन वयं योग्यतां प्राप्नुयः। योग्यतया वयं धनं प्राप्नुमः, धनात् धर्म प्राप्नुमः, धन्येन धर्मचरणं सामर्थ्यं भवति, धर्मात् सुखं प्राप्नुमः। सम्यक्। अवन्तिका, तृतीयं सुभाषितं, तस्य अन्वयं तात्पर्यार्थं तथा वदतु। विदेशेषु धनं विद्या। विदेशेषु धनं विद्या
वयस्नि व्यसने व्यसनेषु व्यसनेषु धनं मत्तिः मतिः परलोके धनं धर्म शीलं सर्ववयधनं वै वैधनम् अन्वयः विदेशेषु विद्याधनं व्यसनेषु मतिः धनं परलोके धर्मः धनं शीलं सर्वत्र धनं तात्पर्यार्थ अन्यस्मिन् देशो विद्या सम्पत्तिः भवति सङ्कटकाले बुद्धिः एवं सम्पत्तिः भवति परलोकसाधनार्थ धर्मः समपतिः भवति उत्तमगुणाः सर्वत्र मूल्यवन्तः भवन्ति व्यसनेषु इत्युक्ते व्यसनम् इत्युक्ते सङ्कटकाले धनं मतिः बुद्धिः तनिषः चतुर्थं सुभाषितं तस्य अन्वयं तात्पर्यार्थं च वदतु अलसस्य पुनः वदतु अर्थात अवगतम् सुभाषितस्य अर्थम् अवगतम् अलसम् अलसं किम् अस्ति अलसः कः अस्ति सम्यक् आलस्यं त्यजामः अस्य सुभाषितस्य तात्पर्यं भवति संक्षिप्तरूपेण सम्यक् पलोमि वदतु जलबिन्दुनिपातेन क्रमशः पुर्युते घटः स हेतुः सर्वविद्यानां धर्मस्य च धनस्य च अन्वयः घटः क्रमशः जलबिन्दुनिपातेन पुर्यते सर्वविद्यानां धर्मस्य च धनस्य च सः हेतुः तात्पर्यार्थ जलस्य बिन्दूनां क्रमशः पत्नेन यथा घटं पूर्णं भवति तथैव स्वल्पेन अभ्यासेन आचरणेन सङ्घनेन च वयं विद्यां धर्मं धनं च सम्पादितुं शक्नुमः अस्तु अन्वयः किम् अस्ति इदानीं पश्यतु प्रायशः शास्त्रेषु तत्र श्लोकाः सन्ति किमस्ति महाभारते श्लोकाः सन्ति सुभाषितानि सन्ति तत्र किञ्चित् किमस्ति यथा कवि तत्र तस्य तस्मिन् श्लोके किमपि वक्तुम् इच्छति सः किञ्चित् काव्यदृष्ट्या किञ्चित् किमस्ति तत्र संशोधनं करोति किमपि किञ्चित् संक्षिप्तरूपेण तस्य किञ्चित् किमस्ति तत्र आभूषणं युक्त भाषायाः प्रयोगं करोति यदा कदा क्लिष्टं भाषायाः प्रयोगं करोति तो किं वयं कुर्मः तो श्लोकम् अस्ति अथवा सुभाषितम् अस्ति भाषा किञ्चित्
क्लिष्टकरम् अस्ति, क्लिष्टम् अस्ति, गूढभाषा अस्ति। तो वयं यदि अन्वयं कुर्मः तो वयं तं श्लोकं वयं किञ्चित् एकम् एकेन एके वाक्ये किञ्चित् किमस्ति सरलभाषायां लिखामः। सरलभाषा किमस्ति, तत्र एक कर्ता अस्ति, एक कर्मपदमस्ति, अथवा अन्ते तत्र क्रिया अस्ति। यथा वयं किमस्ति तत्र सिम्पल् सेण्टेन्स् सरलवाक्यं वदामः खलु आङ्ग्लभाषायां, सब्जेक्ट् ऑब्जेक्ट् वर्ब्। तस्मिन् यदि वयं श्लोकं वयं लिखामः एकवारं सरलरूपेण, तो अन्वयम् इति वदामः। अनन्तरं तस्य श्लोकस्य, तस्य सुभाषितस्य तात्पर्यं किम् अस्ति, तात्पर्यं वयं जानीमः। तात्पर्यम् अस्य सुभाषितम् उक्त्वा तत्र कविः अथवा कोऽपि किं वक्तुम् इच्छति, तस्य तात्पर्यं भवति, तस्य अर्थं भवति पूर्णश्लोकस्य। अस्तु, अग्रे गच्छामः। पावकी षष्ठस्य श्लोकस्य अन्वयं तात्पर्यं श्लोकं च सुभाषितं च वदतु। आलस्यं हि आलस्यं हि मनुष्यनां शरीरस्थो महान् रिपुः नास्त्युद्यं युध्यमसमो बन्धुः कृत्वा यं नावसिदति। इदानीं वयं पश्यतु, प्रथमं सुभाषितस्य प्रथमवाक्यं वयं सरलभाषायां लिखामः। तत्र कर्ता किम् अस्ति, अनन्तरं तत्र क्रियापदं किम् अस्ति, अनन्तरं द्वितीयवाक्यं सरलवाक्येन वयं लिखामः। अस्तु, पठतु एकवारम्। आलस्यं हि आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः इत्युक्ते शत्रुः। शत्रुः जानाति वा? शत्रुः किम् अस्ति, कोऽपि वदति वा? एनिमि। सम्यक्, अग्रे। उद्यमसमो बन्धुः। समो बन्धुः नास्ति यं कृत्वा नावसिद्धति। अग्रे तात्पर्यार्थं वदतु। शरीरे स्थितं आलस्यमेव मनुष्याणां महान् शत्रु अस्ति। प्रत्यनसमानः बन्धु कोऽपि नास्ति। उद्यमशीलः कदापि जीवने पराजिते
पराजितः न भवति। सम्यक्, सरलमस्ति। यथा पूर्वम् एकस्मिन् सुभाषिते वयं पठितवन्तः, आलस्यं हि मनुष्यस्य शरीरे तस्य शत्रुः, महान् शत्रुः अस्ति। परन्तु तस्य बन्धुः किम् अस्ति, तस्य मित्रं किम् अस्ति, कोऽपि मनुष्यस्य उद्यमशीलता, प्रत्यन्न, सः प्रत्यन्नं करोति, सः उद्यमशीलः भवति, उद्यमी भवति। यः उद्यमी भवति सः जीवने कदापि पराजितः न भवति। अस्तु, अग्रे गच्छामः। कस्य अवसरम् अस्ति? अवन्तिकायाः अस्ति, तनुषस्य अस्ति? अवन्तिका, वदतु। चिन्तनीया हि विपदाम क्षम्यताम् आदावेव प्रतिक्रिया न कूपकननं युक्त प्रदीपते वह्निना, वह्नि तत्र न अस्ति, वा अधः, तस्य अधः न अस्ति। वह्निना गृहे वह्निना इत्युक्ते, वह्निना इत्युक्ते अग्नि, अग्निः अस्ति खलु। अन्वयं वदतु। अन्वयं विपदाम् आदौ एव प्रतिक्रिया चिन्तनीया वह्निना गृहे प्रदीप्ते कूपखननं न युक्तम्। अध्यापिकार्थं किमस्ति? अर्थम् एकवारं तात्पर्यार्थं वदतु, अनन्तरं अहं वदिष्यामि किम् अस्ति सरलभाषया। विप्ततेः आगमनतः पूर्वम् एव तत्समुखीकरणार्थ उपायः करणीयः। गृहं यदा अग्निना प्रदीप्तं भवति तदा कूपखननं न युक्तम्। कूपः जानाति वा? कूपः किम् अस्ति? वेल् वयं वदामः खलु। तो यदि वयं कूपस्य निर्माणं कुर्मः, खननं कुर्मः, खननं जानाति वा? डिगिङ्ग्। तो कूपखननं वयं कुर्मः तो किं भवति? जलम् आगच्छति खलु, उपरि उपरि जलम् आगच्छति, कूपखननं वयं कुर्मः। तो यदि कूपस्य खननं न कुर्मः तो जलं न आगच्छति। खननं तस्य खननं पश्चात् एव जलम् आगच्छति। इदानीं किम् अस्ति? गृहम् अस्ति, प्रायशः किम् अस्ति इदानीं तो नल्लिका अस्ति तत्र गृहेषु, परन्तु तत्र किम् अस्ति, ग्रामे अस्ति न, गृहाः सन्ति खलु, गृहाणि सन्ति। तो यदि ग्रामे विलेज् वदन्ति खलु, तत्र ग्रामे वयं पश्यामः तत्र किम् अस्ति, जलं कथं वयं प्राप्तुं शक्नुमः? कूपखननं द्वारा। कूपः अस्ति न, तो तस्य कूपे जलम् अस्ति। तो यदि गृहे अग्निः किम् अस्ति, यदा अग्निना प्रदीप्तं भवति तस्मिन् समये एव वयं कूपखननं कुर्मः, तो जलम् उपयोगं कृत्वा अग्निनां वयं शमनं कर्तुं न शक्नुमः खलु। तो वयं किम् एवं पूर्वमेव कूपस्य वयं निर्माणं कुर्मः। यदा भविष्यकाले अग्निना प्रदीप्तं गृहं भवति तस्मिन् समये वयं जलं शीघ्रं स्वीकर्तुम् अग्निनां शमनं कर्तुं शक्नुमः। अस्य सुभाषितस्य अर्थम् अस्ति, किम् अस्ति इदानीं परीक्षा भविष्यति। किम् अस्ति? मे मासे परीक्षा भविष्यति। मे मासे परीक्षा भविष्यति। मे मासे प्रथमे सप्ताहे सप्तमे दिनाङ्के परीक्षा भविष्यति वयं जानीमः। तो किं कुर्मः? तत्र अवकाशः आगच्छति, शनिवासरः आगच्छति, विद्यालयः नास्ति, रविवासरः आगच्छति, तत्र विद्यालयः नास्ति, अवकाशः अस्ति, तो इदानीं निद्रां करोमि, अहं क्रीडामि, अहं किम् अस्ति तत्र सङ्गणके अहं क्रीडां करोमि, मया किमस्ति मित्रेण सह खलु, एवं न?
तो वयं किमस्ति वयं तस्य सिद्धतां परीक्षायाः न कुर्मः। एवं किमस्ति इदानीं किञ्चित् परिवर्तनं भवति। इदानीं परीक्षा मे मासे 7मे दिनाङ्के न भवति। इदानीं शिक्षिका सूचयति किञ्चित् परिवर्तनं भवति। इदानीं तृतीयदिनाङ्के परीक्षा भवति। अहं किं करोमि इदानीम्, अहं तो सिद्धा नास्ति, अहं तो किमपि न पठितवती, इदानीं परीक्षा आगमिष्यति एव। तस्मिन् समये एव पाठनं कुर्मः वा? पठनं पाठनं न, किञ्चित् पूर्वमेव वयं जानीमः परीक्षा भविष्यति, तस्य किञ्चित् किमस्ति सर्प्रैस् टेस्ट् अपि भवितुं शक्नोति। तो वयं पूर्वमेव प्रतिदिनं किञ्चित् किञ्चित् पठित्वा साधयामः पाठं। यदि वयं तस्मिन् समये एव पूर्वं किञ्चित् पूर्वं कालान्तरं पूर्वं वयं पाठस्य पठनं कुर्मः तो सम्यक् अङ्कान् न प्राप्स्यामः खलु। एवमेव धनस्य सञ्चयनम् एव कुर्मः, विद्यायाः सञ्चयनम् एवं कुर्मः, धनस्य एवं कुर्मः। इदानीं धनम् आगच्छति, मम सैलरी आगच्छति, अहं किञ्चित् आनन्दं करोमि, अहं बहिः गत्वा सुन्दराणि सुन्दराणि वस्त्राणि क्रीणामि, सम्यक् सम्यक् उपहारगृहे गत्वा अहं खादामि, व्यञ्जनानि स्वादु व्यञ्जनानि खादिष्यामि। तो यदि विपत्तिकालम् आगच्छति, कोऽपि दुर्घटना भवति, कोऽपि रोगः आगमिष्यति, तस्मिन् समये अहं धनस्य सञ्चयनं न कृतवान्। तो तस्मिन् समये एव अहं धनं गत्वा अहं प्राप्तुं शक्नोमि न, अहं धनस्य सञ्चयनं न कृतवती। तो विपत्तिकाले आगमनात् पूर्वमेव तस्य उपायं करणीयः। यदि गृहे अग्निना ज्वलिता भवति, तस्मिन् समये एव तस्य उपायं न कुर्मः। अवगतम्? तनिषः पुनः वदतु तनिषः। लोभकारणेन तनिषः लोभः किं? लोभः इत्युक्ते किम्? अर्थं किम्? लोभः इत्युक्ते लोभात् क्रोधः प्रभवति। लोभः इत्युक्ते ग्रीडिनेस्, ग्रीडी। अस्तु, पलोमि, पठतु। सत्यं ब्रूयात्, सत्यं ब्रूयात्, प्रियं ब्रूयात्, न ब्रूयात् सत्यमप्रियं, प्रियं च नानृतं ब्रूयात्, एषः धर्मः सनातनः। अन्वयः सत्यं ब्रूयात्, प्रियं ब्रूयात्, अप्रियं सत्यं न ब्रूयात्, अनृतं प्रियं न ब्रूयात्, एषः सनातनः धर्मः। तात्पर्यार्थः कश्चिदपि जनः प्रियं सत्यं वदेत्, अप्रियं सत्यं न वदेत्, अपि च प्रियम् असत्यम् अपि न वदेत्, एषः एव सनातनः धर्मः। सत्यम् असत्यं विषये एतत् सुभाषितं किञ्चित् वदति। कस्य सत्यस्य वयं किमस्ति वाचनं कुर्मः? सत्यं किं प्रकारः, कः प्रकारः सत्यस्य,
वयं वचनं किमस्ति वदामः, यस् सत्यं प्रियः अस्ति, कर्णप्रियः अस्ति, यत् सत्यं श्रुत्वा जनाः प्रीतिः अनुभवन्ति, तं सत्यं वदामः, अप्रियं सत्यं न वदामः। यदि कोऽपि सत्यं श्रुत्वा कस्य मनसि दुःखं भवति, एतं सत्यं न वदामः। अनन्तरं प्रियम् असत्यम् अपि न वदामः। अप्रियं सत्यं तथा प्रियं सत्यम् असत्यं। कोऽपि किमस्ति असत्यं यदा मनसि कोऽपि श्रुत्वा बहु आनन्दम् अनुभवति तदपि न वदामः। एषः एव सनातनधर्मः, एषः एव अस्माकं सनातनधर्मः अस्ति। अस्तु पावकी, अन्तिमं सुभाषितं वदतु। परोपकाराय फलन्ति वृक्षः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकारार्थ मिधं शरीरं वृक्षाः परोपकाराय फलन्ति नद्यः, परोपकाराय वहन्ति गावः, परोपकाराय दुहन्ति। तथा च इदं शरीरं परोपकारार्थं वृक्षः अन्येषाम् उपकाराय फलन्ति। नद्यः अन्येषाम् उपकाराय प्रवहन्ति, गावः अन्येषाम् उपकाराय दुग्धं यजन्ति। इदम् अस्माकं शरीरम् अपि अन्येषाम् उपकाराय अस्ति। तो परोपकाराय अस्य पदस्य अर्थं किं? परोपकाराय किम् अस्ति? परोपकारं किं कुर्मः? उपकारं किम् अस्ति? अन्येषां कृते वयं कोऽपि कार्यं कुर्मः न? वदतु किम् अस्ति? अन्येषां कृते हेल्प् करोतु। सम्यक् तदेव। वृक्षाः सन्ति खलु, आम्रफलस्य फलानां वृक्षाः सन्ति, सेवफलानां वृक्षः अस्ति, नारिकेलस्य वृक्षः अस्ति। तो वृक्षाः स्वयमेव स्वस्य फलं खादन्ति वा? न। वृक्षाः अन्येषाम् उपकाराय फलन्ति, अन्येषां कृते फलानि स्वस्य फलानि यच्छन्ति खलु। स्वयमेव ते स्वस्य फलं खादन्ति वा? वृक्षः स्वयमेव नारिकेलस्य फलं खादति वा? नारिकेलस्य वृक्षं न, अन्येषां कृते ते फलानि यच्छन्ति खलु। एवमेव नद्याः, गंगा नदी अस्ति, यमुना नदी अस्ति, कावेरी नदी अस्ति, नद्यः बहुवचनं। नद्यः अन्येषाम् उपकाराय प्रवहन्ति। प्रवहन्ति जानन्ति वा? वहति। नदी वहति, नद्यः वहन्ति, प्रवहन्ति। फ्लो खलु। अन्येषां कृते ते किमस्ति, ते जलं ददाति खलु। नदी सा अन्येषां कृते जलं ददाति न,
नद्यः तत्र यच्छन्ति न, प्रवहन्ति न जलं, यच्छन्ति। एवमेव गावः अस्ति, धेनुः अस्ति, धेनुः स्वस्य दुग्धं किम् अस्ति, क्षीरं स्वयमेव पिबति वा न, अन्येषाम् उपकाराय ददाति, यच्छति। एवमेव अस्माकं मनुष्यस्य शरीरम् अपि अन्येषाम् उपकाराय अस्ति। सहायं कुर्मः अन्येषाम्, अन्यजनानां यथाशक्ति। अस्य सुभाषितस्य तात्पर्यमस्ति। अस्तु, इदानीं शब्दार्थः सति अस्ति। तनिषः पठति वा एकवारम्? भद्राणि। कश्चित कोई एनी दुख भाग दुखी sorrowful माँ नहीं let not पात्रता योगम्यता eligibility योगम्यता योग्यता eligibility अविद्यस्य विद्याहीन का uneducated अधनस्य धनीन का पूर कुतः कहाँ से where from ब्रूयात बाले speak व्यसनम संकट क्राइसिस प्रवहन्ति बहते हैं फ्लो नावसीदति पराजित नहीं होता इनविंसिबल। अभ्यासं पश्यामः। इदानीं पाठे लिखितानि श्लोकान् उच्चैः पठतत्, गायत्, स्मरत च। वयं कृतवन्तः यथोदाहरणं योजयत्, मैच द फॉलोइंग। अस्तु, सम्यक्। फॉलोमी करोति वा? विद्या विद्या विनयं ददाति। सर्वे सुखिनः सन्तु। आलस्य विद्या कुतः, लोभात् कामः प्रजायते। सम्यक्। सत्यं ब्रूयात्। सम्यक्। इदं शरीरं परोपकारार्थं। सम्यक्। एकपदेन उत्तरत। तनिषः का वदति? अवन्तिका वक्तुं शक्नोति वा? सर्वे कानि पश्यन्तु पुस्तकमस्ति? प्रथमं सुभाषितमहं चिन्तयामि, तत् अस्मिन् अस्य प्रश्नस्य उत्तरं भवति। एकमेव पदं वदतु उत्तरम्। एकनिमिषम्। सर्वे कानि पश्यन्तु। सर्वे कानि पश्यन्तु। सर्वे भद्राणि पश्यन्तु। भद्राणि एव, एकमेव पदं वदतु। अस्तु, इदानीं सुखं कस्मात् भवति? सुखं कोऽपि वदति वा उत्तरं? कोऽपि जानाति चेत् वदतु, सुखं कस्मात् भवति? तनिषः, पलोमि। धर्मात्। धनार्थम् आगच्छति, धर्मात् आगच्छति। अन्य किं भवति? सम्यक् नास्ति, पुनः पश्यतु। सुखं कुत्र आगच्छति? मङ्गलं पश्यन्तु। पश्यतु।
मङ्गलं पश्यन्तु सुखं धनार्धमं ततः सुखं धनार्धम धनार्धम धनात् धर्मं धनार्धम अस्तु कस्य मित्र न भवति एवं स्वयमेव एकवारं पठित्वा लिखित्वा आगच्छन्तु उत्तराणि शीघ्रं शीघ्रं कस्य मित्रं न भवति अधनस्य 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 यस्मिन् समीपे धनं नास्ति अलसस्य सुभाषितं सम्यक् अस्ति परन्तु किं पृच्छति अधनस्य कुतो मित्रं पश्यतु अधनस्य मित्रं कुतः सम्यक् पठतु कः पापस्य कारणं लोभः लोभः सम्यक् कीदृशं सत्यं न ब्रूयात् प्रियं प्रियं अप्रियं न प्रियं किमर्थम् अप्रियं सत्यं शीलं कुत्र धनं सर्वत्र सत्यं शरीरस्य महान् रिपुः कः आलस्यं आलस्यं सम्यक् इदं शरीरं किमर्थम् अन्तिमं परोपकारार्थं परोपकारार्थम् एकवाक्येन उत्तरता इदानीम् एकेन वाक्येन उत्तरं वदतु तौ नाशाय भवतः लोभः मोहः च एतौ अस्ति खलु घटः धनः च घटः जलबिन्दु जलस्य बिन्दूनां क्रमशः पतनेन घटं पूर्यते अनन्तरं विदेशे व्यसने च धनभूते के विदेशेषु विद्या धनभूत विदेशे विद्या एव धनं व्यसने बुद्धिः एव धनं सम्यक् परोपकाराय काः वहन्ति काष्ठाः वहन्ति परोपकाराय वृक्षाः फलन्ति नद्यः वहन्ति वृक्षाः फलन्ति परन्तु वहन्ति ते पृच्छन्ति काः वहन्ति नद्यः वहन्ति खलु काश्च वहन्ति गावः कदा कूपखननं न युक्तं कदा सम्यक् न भवति गृहं यदा अग्निना प्रदीप्तं भवति तदा कूपखननं न युक्तं तस्मिन् समये न सम्यक् भवति तस्य पूर्वमेव खननं कुर्मः अस्तु अग्रे गच्छामः सम्यक् अधो निर्दिष्टानाम् एकवचनान्तरूपाणि लिखत् बहुवचने अस्ति इदानीम् एकवचनरूपम् अस्य पदस्य वदतु भवन्तु एकवचनरूपं किं भवति भवति पश्यन्तु पश्यति वहन्ति वहति फलन्ति फलति गच्छामः गच्छति गच्छति गच्छतः गच्छन्ति गच्छसि गच्छतः गच्छत गच्छामि गच्छावः गच्छामः तस्य एकवचनरूपं गच्छति धावामः धावति धावति कुर्वन्ति कुर्वति पुनः चिन्तयतु पुनः करोमि करोति करोमि करोति करोति सम्यक् वयं पठितवन्तः न खलु
उत्पद्यन्ते किम् आगच्छति? उत्पद्ये पुनः चिन्तयतु। उत्पद्यते पद्यति। इदानीं पुनः तत्र पाठे पश्यतु किम् आगच्छति क्रियापदं सम्यक् किं भवति? पश्यतु, तनिषः वदति वा? कुर्वन्ति। अस्तु, कुर्वन्ति बहुवचनरूपम् अस्ति, तस्य एकवचनरूपं करोति। अस्तु, पठित्वा आगच्छन्तु। पुस्तके एव सर्वाणि उत्तराणि सन्ति। सुभाषितस्य आशयस्य अनुसारं क्रमेण योजयत्। अलोमि कृतवती वा? विद्या विनयः क्रमेण लिखतु। किम् आगच्छति? धर्मः धर्मः सम्यक्। अनन्तरं विद्या विनयः धर्मः अनन्तरम् एवं न? अस्तु, अनन्तरं लोभात् क्रमं वदतु, सीक्वेन्स् वदतु, सीक्वेन्स्। पापं क्रोधः क्रोधः अनन्तरं कामः कामः पापं शोकः मोहः नाशः कामः। सीक्वेन्स् वदतु। धनम् अनन्तरं तृतीयस्य धनं विदेशे विद्या धनम्। सम्यक् एव। अस्तु, अग्रे गच्छामः। रिक्तस्थानं पूरयत। अध्यापिका जलं पिबामि वा? जलं पीत्वा आगच्छतु। अस्माकं बन्धुः के? उद्यमः अस्माकं बन्धुः। पावकी न वदति, किमर्थं? पावकी वदतु। विद्यां प्राप्नुमः। कथं विद्यां प्राप्नुमः? अभ्यासेन। सम्यक्। अनन्तरं धनं न प्राप्नोति। अमित्रः परोपकाराय वहन्ति। नद्यः सम्यक्, उत्तमम्। आम् अथवा न इति वदत। विद्या विनयं ददाति। आम् न? सम्यक्। आलस्य अस्माकं बन्धुः अस्ति। आम् न? सर्वे भवन्तु सुखिनः। आम् न? आम्। लोभः आमेव, सर्वे भवन्तु सुखिनः। आम्। लोभः पापस्य कारणम्। परोपकाराय भवन्ति शत्रवः। न सम्यक्। सत्यं ब्रूयात्। न ब्रूयात् किं ब्रूयात् वयं वदामः। न सत्यं न वदामः। एवं तनिष्? आम् आम् न आम् किम्? आम् सत्यमेव वदतु। ब्रूयात् समानम्। आम्। विदेशेषु धनं धर्मः भवति। न प्रयत्नसमानः बन्धुः कोऽपि नास्ति। न आम्। मूषिका पुनः मूषिका। एतत् पाठम् एकवारं पठित्वा अभ्यासान् वयम् एकवारं परिशीलयामः। अनन्तरं सम्यक् पठित्वा अभ्यासान् कृत्वा आगच्छन्तु। शीघ्रं वयं चर्चां कुर्मः आगामिकक्षायाम्। अस्तु। प्रथमं अवन्तिका वदति वा? पुरातनकाले मम समीपे पुरातनकाले गङ्गातीरे कश्चन आश्रमः आसीत्। इत्युक्ते किम्? अस्ति। तस्य भूतकालार्थे वयम् आसीत्
Like it अस्य was there. अस्य रूपं वयं प्रयोगं कुर्मः भूतकालात् खलु अग्रे तत्र यज्ञ यज्ञवल्क्य याज्ञवल्क्यानानां नाम याज्ञवल्क्या नाम महर्षिः वसति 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 स्मापि वयं भूतकालार्थे तस्य प्रयोगं कुर्मः सः कदाचित् शयनः किमस्ति तत्र किं वदामः meditating. ईगल् वल्चर् तदेव अस्ति खलु वयं पठितवन्तः न सरला पुस्तिकायां अस्तु पुनः एकवारम् अवलोकनं कुर्मः अस्तु अग्रे गच्छामः मुखात् पतिताम् एकं मूषिकां दृष्टवान् किमस्ति he saw पश्यति दृष्टवान् करुणाया सह महर्षिः तं मूषिकाम् आश्रमं नीतवान् तत्र सः मन्त्रबलेन तं मूषिकां कन्यां कृतवान् सः तं कन्यां स्वपुत्रीम् इव पालितवान् पलोमि पठति वा इदानीं कालान्तरे सा कन्या विवाहयोग्या अभवत् याज्ञवल्क्यः सूर्येन सह तस्याः विवाहं कारयितुम् इष्टवान् अतः सः पुत्रीं पृष्टवान् भवती सूर्यं परिनेष्यति किम् इति तदा सा उक्तवती अहं सूर्यस्य तापं सोढुं न शक्नोमि अतः इतोपि उत्तमम् अन्यं वरं भवान् सूचयतु इति पावकी पठति वा ऋषिः सूर्यं एव पृष्टवान् भगवान् भवतः अपेक्षया उत्तमः कः इति सूर्यः उक्तवान् मेघः माम् आच्छाद्य तिष्ठति आच्छाद्य तिष्ठति सः मम अपेक्षया बलवान् अस्ति अतः सः एव उत्तमः अस्ति इति एव अस्तु धन्यवादः तनिषः पठति वा ऋषिः मेघम् आहूतवान् पुनः पुत्रीं पृष्टवान् भवती एदं परिणेष्यति किम् इति परिणेष्यति अर्थं किं तनिषः अंडरस्टैंड married will you marry him or her एतस्य वर्णः कृष्णः अतः एषा मास्तु इतोपि उत्तमं वरं सूचयतु भवान् इति सा उक्तवती पठतु समापयतु ऋषिः मेघं भवतः अपेक्षया बलवान् कः इति पृष्टवान् मेघः उक्तवान् वायुः ऋषिः वायुम् आहूतवान् परन्तु पुत्री वायुम् अपि न अङ्गीकृतवती इतोपि बलवान् कः अस्ति इति पृष्टवती अहं पर्वतं कम्पयितुं न शक्नोमि अतः पर्वतः एव बलवान् इति वायुः कथितवान् अनन्तरं ऋषिः पर्वतसमीपं गतवान् परन्तु पर्वतः उक्तवान्
यद्यपि अहं बलवान् तथापि मूषकः मम शरीरे बिलं करोति, अतः मूषकः एव मम अपेक्षया बलवान् इति। ऋषिः मूषकम् आहूय पुत्रीं पृष्टवान्, भवती एतं परिणेशयति किम् इति। सा सन्तोषेण अङ्गीकृतवती। अतः ऋषिः तां कन्यां मूषिकां कृत्वा मूषकेन सह तस्याः विवाहं कारितवान्। सम्यक्। शब्दार्थान् पठति वा पलोमि? कश्चन कोई someone याज्ञवल्क्य नाम याज्ञवल्क्या नाम के याज्ञवल्क्या by name कदाचित कभी once शनेशस्य मुखात् बाज की चीजों से from the mouth of a falcon पितताम गिरी हुई पतिताम गिरी हुई fallen down अपत्यानि अपत्यानि सनातन children संतान children आश्चाग्य धक कर having covered सह श्रद्धा हजारों in thousands आहु बुलाकर having called। अस्तु, इदानीं पश्यतु। पाठे स्थूलमुद्रितानि पदानि कथवतु प्रयोगस्य उदाहरणानि सन्ति। कथवतु प्रयोगः किं? सफिक्स् जानीमः खलु आङ्ग्लभाषायां, तदेव एकः कथवतु प्रत्ययः अस्ति। तस्य प्रयोगं कृत्वा वयं भूतकालं बोधितुं शक्नुमः। यथा दृष्टवान्, नीतवान्, कृतवान्, पालितवान्, इष्टवान्, पृष्टवान्। इदानीं पश्यतु, दृष्टवान्, नीतवान्, कृतवान्, पालितवान्, इष्टवान्, पृष्टवान् पुल्लिङ्गे सन्ति। उक्तवती स्त्रीलिङ्गे अस्ति। कथवतु प्रयोगस्य प्रयोगं। पृष्टवान् पुल्लिङ्गे, उक्तवान् तत्र लिङ्गभेदः अस्ति। आहूतवान् पुल्लिङ्गे, पृष्टवान् पुल्लिङ्गे, उक्तवती स्त्रीलिङ्गे। पृष्टवान् पुल्लिङ्गे, उक्तवान् पुल्लिङ्गे, आहूतवान् पुल्लिङ्गे, अङ्गीकृतवती स्त्रीलिङ्गे अस्ति, पृष्टवती स्त्रीलिङ्गे अस्ति। क्रियापदस्य प्रयोगं भूतकालार्थे। कथितवान् पुल्लिङ्गे, गतवान् पुल्लिङ्गे, उक्तवान् पुल्लिङ्गे, पृष्टवान् पुल्लिङ्गे, अङ्गीकृतवती स्त्रीलिङ्गे, कारितवान् पुल्लिङ्गे। इदानीं पश्यतु, एतस्मिन् पाठे भूतकालद्योतनाय स्थूलाक्षरैः कथवतु प्रत्ययान्तानि रूपाणि प्रयुक्तानि सन्ति। कानिचन कथवतु प्रत्ययान्तानि रूपाणि यथा, इदानीम् अवन्तिका पठति वा? गच्छति क्रियापदमस्ति, तस्य पुल्लिङ्गे कथवतु प्रयोगस्य कृत्वा वयं रूपम् आगच्छति गतवान्। स्त्रीलिङ्गे गतवती रूपं भवति। एवं पठतु। गच्छति गतवान् गतवती, पिबति पितवान् पिबति पीतवान् पीतवती, आनयति आनीतवान् आनीतवती, करोति कृतवान् कृतवती, शृणोति श्रुतवान् श्रुतवती, इच्छति इष्टवान् इष्टवती, पश्यति दृष्टवान् दृष्टवती, पृच्छति पृष्टवान् पृष्टवती, स्वपिति सुप्तवान् सुप्तवान् सुप्तवती, स्मरति स्मर्तवान् स्मर्तवती, ददाति दत्तवान् दत्तवती, त्यजति त्यजति त्यक्तवान् त्यक्तवान् त्यक्तवती, प्रविशति प्रविष्टितवान् प्रविष्टवान् प्रविष्टवान् प्रविष्टवती, जानति ज्ञानवान् ज्ञातवान् ज्ञातवती, ज्ञातवान् ज्ञातवती, वसति उषितवान् उषितवान् उषितवती, प्राप्नोति प्राप्तवान् प्राप्तवती, पठति पठितवान् पठितवती, खादति खादितवान् खादितवती, धावति धावितवान् धावितवती, लिखति लिखितवान् लिखितवती, स्थापयति स्थापितवान् स्थापितवती,
प्रक्षालयति प्रक्षालितवान् प्रक्षालितवती प्रेष्यति प्रेषितवान् प्रेषितवती चिन्तयति चिन्तितवान् चिन्तितवती सेवते सेवितवान् सेवितवती आचरिति आचरति आचरति आचरितवान् आचरितवती इदानीम् अभ्यासान् पाठे कृतवतु प्रत्यान्तपदानि चित्वा लिखतु है ना। अहं पृच्छामि आगामी कक्षायाम् एकवारं पठन्तु अस्तु। पठित्वा आगच्छन्तु, अहं पृच्छामि अस्तु।